नमस्ते प्रिय प्रेक्षकाः। ज्योतिषशास्त्रे दिग्ग्रहयोगविषयः एव अहम् अत्र चर्चां करोमि। अत्र दिग्ग्रहयोगे कौ ग्रहौ आगतौ स्तः कुज गुरु एव अनयोः योगयोः फलदातारौ भवतः अत्यन्तं शुभयोगः भवति अनयोः ग्रहयोः संयोगः। अथ प्रकरणम् अहं पठामि। पुर्यध्यक्षः सजीवे भवति नरपति प्राप्तवित्तो द्विजो वा सजीवे भवति। जीवेन सह वर्त्यतेति सजीवः। अत्र जीवेन सह गुरुणा साकं कुजः कीदृशं नरं जनयति? पुराध्यक्षं नरं जनयति। सः पुराध्यक्षः भवति। अत्र पुरः इत्यस्य बहु समानजातीयानां सङ्घः पुरः पत्तनः इत्यर्थः। सः पुर्यः अध्यक्षस्थाने आरोहति। स्वस्य पुरे सः प्रधानी भवति इत्यर्थः। पुर्यध्यक्षः, पुर्यः अध्यक्षः, पुर्यध्यक्षः। सजीवे गुरुणा सह कुजः सः नरपतिप्राप्तविद्यः भवति। नरपतिना प्राप्तं वित्तं यस्य सः नरपतिप्राप्तविद्यः सः राजसत्कृतः भवति। राजा तं धनं ददाति। अत्र द्वयोः ग्रहयोः सम्मेलने भवन्तः अत्र द्वयोः कुज गुरोः योगे सूक्ष्मपठनं कर्तव्यं। कुजः कः भवति? सेनानायकः भवति। सत्त्वबलगुणयुक्तः भवति। सेनानायकः कुजः आचार्यग्रहेण गुरुणा साकं दिग्ग्रहयोगे कुजस्य सेनाधिपत्यस्य नेतृगुणं गुरोः बौद्धिकगुणं च सम्यक् रीत्या योजयति। अतः एव नरपतिः राजा अपि तं सत्करोति, धनं ददाति इत्यर्थः। नरपतिप्राप्तवित्तः। अथ प्रकरणस्य अन्त्यभागः द्विजो वा सः द्विजः भवति। द्विजः कः? ब्राह्मणः भवति द्विजः। द्विर्जायते इति द्विजः। द्विजमत्र विजानीहि द्वाभ्यां तस्य जनिर्भवेत्। जन्मना कस्यचित् पुत्रः अपरस्य क्रियावशात् च। एषः एव द्विजपदस्य अर्थः। सः द्विजः भवति। अर्थात् प्रथमः कस्यचित् पुत्रः भूत्वा ततः परं कर्मणा ब्राह्मणत्वं प्राप्नोति इत्यर्थः। धन्यवादः।